ओम श्री परमात्मने नमः। गीताभ्यासे 11-23 रूपं महत्ते बहुवक्त्रनेत्रं रूपं महत्ते बहुवक्त्रनेत्रं पदच्छेदे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं पदच्छेदे महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं पदच्छेदे बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं दृष्ट्वा लोकाः प्रव्यथिताः तथा अहं। वाक्यांशः विश्लेषण। उद्देश्य विभागे कर्तृपदीयः, विधेय विभागे कर्मपदीयः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः। महाबाहो महत् बहुवक्त्रनेत्रं बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं रूपं ते दृष्ट्वा लोकाः यथा प्रव्यथिताः अहं तथा प्रव्यथितः। अन्वयशः शब्दाभ्यास। महाबाहो महाबाहो महाबाहु विशेषणम्। अत्र पुल्लिङ्गं संबोधनम् एकवचनं। महान्तौ बाहु यस्य सः महाबाहुः बहुव्रीहि। महान्तौ is द्विवचनं, बाहु again द्विवचनं of बाहु। ते महत् भक्तु बहुवक्त्रनेत्रं बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं रूपं दृष्ट्वा यथा लोकाः प्रव्यथिताः। ते युष्मत् सर्वनाम षष्ठी एकवचनं। महत् ह्यूज विशेषणम्। अत्र नपुंसकलिङ्गं द्वितीया एकवचनं। बहुवक्त्रनेत्रं बहुवक्त्रनेत्र विशेषणम्। अत्र नपुंसकलिङ्गं द्वितीया एकवचनं। बहुभिः वक्त्रैः नेत्रैः यत् तत् बहुवक्त्रनेत्रं बहुव्रीहि और बहूनि वक्त्राणि नेत्राणि च यस्य तत्। बहु संख्या विशेषणं मेनी। वक्त्रं विशेषणं प्रायः नपुंसकलिङ्गं वक्त्रं वक्ति अनेन वच्करणेन स्ट्रन् द माउथ द फेस। नेत्रं नेत्रं नयति नीयते वा अनेन नी स्ट्रन् लीडिंग कंडक्टिंग डायरेक्टिंग। कर्मणा दैव नेत्रेण जंतुदेहोपपत्तये। दिस इज फ्रॉम भागवतम। सो नेत्रम द आई। बहुबाहुरुपादम बहुबाहुरुपाद विशेषणम्। अत्र नपुंसकलिङ्गं द्वितीया एकवचनं। बहुभिः बाहुभिः ऊरुभिः पादैः यत् तत् बहुबाहुरुपादं बहुव्रीहि और बहवः बाहवः ऊरवः पादाः यस्य तत्। बाहुः आर्म ऊरुः मैस्कुलिन ऊर्णु कर्मणि कु नुलोपश्च दि थाय ऊरु तदस्य यत् वेश्यः। पादः फुट लेग पुल्लिङ्गं। बहूदरं बहूदर विशेषणम्। अत्र नपुंसकलिङ्गं द्वितीया एकवचनं। बहुभिः उदरैः यत्तत् बहूदरं बहुव्रीहि और बहूनि उदराणि यस्य तत्। उदरं स्टमक नपुंसकलिङ्गं। बहुदंष्ट्राकरालं बहुदंष्ट्राकराल विशेषणम्। अत्र नपुंसकलिङ्गं द्वितीया एकवचनं। बहुभिः दंष्ट्रैः करालं दंष्ट्र दंष्ट्रा दंष्ट्रन् टाप टाप makes it strilingam feminine. Dangshtra can be pullingam. A large tooth, tusk, fang. Karala visheshanam. Dreadful, formidable, frightful, terrible. Dangshtra karala having terrible tusks or teeth. Rupam form, countenance. नपुंसकलिङ्गं द्वितीया एकवचनं। दृष्ट्वा दृश् धातोः क्त्वान्तं दृश् दृशिर्
प्रेक्षणे टू सी टू लुक भ्वादिः प्रथमगणीयः परस्मैपदी सकर्मकः अनिट् यथा अव्ययं लोकाः लोक पुल्लिंगम प्रथमा बहुवचनं लोकः लोक्यते असौ लोक घय द वर्ल्ड a division of the universe. Roughly speaking, there are three lokas, Swarga, Prithvi and Patal. But according to a fuller classification, the lokas are 14, 7 higher regions rising from the earth one above the other. That is Bhurloka, Bhuvarloka, Swarloka, Maharloka, Janarloka, Taparloka and Satyaloka or Brahmaloka. And 7 lower regions descending from the earth one below the other. That is Atala, Vitala, Sutala, Rasatala, Talatala, Mahatala and Patala. प्रव्यथिताः प्रव्यथ धातोः क्तविशेषणं प्रव्यथित अत्र पुल्लिंगं प्रथमा बहुवचनं व्यथ प्रथमगणीयः आत्मनेपदी व्यथते व्यथित टू बी सॉरी टू बी पेन्ड vexed or afflicted be agitated or disquieted विश्वम्भरापि नाम व्यथते इति जितमपत्यस्नेहेन अपत्यस्नेहेन for the love towards one's child. न विव्यथे तस्य मनः. To tremble, येषां न वृत्तं व्यथते न योनिः चित्तप्रसादेन चरन्ति धर्मम्. व्यथ, to be afraid. तथा अहं प्रव्यथितः. तथा अव्ययम्. Like that. अहम् अस्मत् सर्वनाम प्रथमा एकवचनम्. I myself. अन्वयार्थ overall meaning. महाबाहो, O mighty armed one. ते महत् बहुवक्त्रनेत्रं बहुबाहुरूपादं बहुदरं बहुदंष्ट्राकरालं रूपं दृष्ट्वा. Having seen your mighty form that has many faces and eyes, vaktra netra, many arms, bahu, uru, thighs, pada, feet, and many bellies, udaram, bahudaushtrakaranam, and is terrible with many tusks or frightening teeth. Yatha lokaha prabhathitaha, the worlds are frightened. Tatha aham prabhita, and also myself. Chando Vishleshana. Rupam Mahatte Bahuvaktra Netram Ekadasha Aksharani. Rupam Ma Dve Dve Eka Hatte B Dve Dve Eka Hu Vaktra Eka Dve Eka Netram Dve Dve Matraha Tataja Gaga Ganaihi इंद्रवज्रा वृत्तम महाबाहो बहुबाहुरूपादम एकादश अक्षर महाबा एका द्वे द्वे हो बहु द्वे एका एका बाहुरु द्वे द्वे एका पादम द्वे द्वे मात्राः यमाता य भानस भ ताराय त यभत गगगणैः don't know which वृत्तम बहुदरम बहुदंष्ट्राकरालं बहुद एका द्वे एका रम बहु द्वे एका एका दंष्ट्राक द्वे द्वे एका द्वे द्वे मात्राः जभान ज भानस भ ताराय त जभत गग गणैः don't know which वृत्तम दृष्ट्वा लोकाः प्रविदितास्तथाहम् एकादश अक्षराणि दृष्ट्वा लो द्वे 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 काः प्रव्य द्वे द्वे एका थितास्त द्वे द्वे थितास्त दृष्ट्वा लोकाः प्रव्य थितास्त थी should be one. 1 2 1 1 to 1 is j द्वे द्वे मात्रा so it becomes mat j gaga ganaihi.
then it would not be Shalini Vrittam. Anyway, I will correct that. अस्मिन् एकादशाध्याये त्रिविंशतितमे श्लोके उपजाति छन्दः स्वाध्याय notes of self-study. There is a fluent prasa, onomatopoeia in Mahabaho, Bahubahurupadam, Bahudaram, Bahudamshrakaralam. The words Bahuvaktra and Bahudaram are repeated rather. See, Aneka Bahudara Vaktra Netram, Bahu, Udara, Vaktra, Netra. Also Ananta Bahum, 11-19. Anek Bahudara Vakram was in 11-16. Ananta Bahum was in 11-19. Sanjay also has mentioned the same description. See, Anek Vaktra Nayanam, 11-10. These descriptions bring to mind the mention of the Supreme Purusha in Purusha Suktam as Sahasrashirsha Purusha, Sahasraksha Sahasrapa. How interesting that from these references we get the synonyms Netra, Nayana, Akshi. I should add Lochanam, Ambam, Ambakam and Chakshu. In Amarkosha, all meaning eye. In Amarkosha 2-5-715, Lochanam, Nayanam, Netram, Ikshanam, Chakshurakshini. All in all, truth is one. The sages state it variously due to their choice of words. Ekam sat vipraha bahudha vadanti. Shubhamastu.